హరి ఓం. శ్రీ మూకపంచశతి స్తుతి శతకము మూడవదైనది స్తుతి శతకము. పాండిత్యం పరమేశ్వరి స్తుతి విధౌ నైవాశ్రయంతే గిరాం. పాండిత్యం పరమేశ్వరి స్తుతి విధౌ నైవాశ్రయంతే గిరాం. వైరించాన్యపి గుంభనాని విగళద్గర్వాణి సర్వాణి తే. వైరించాన్యపి గుంభనాని విగళద్గర్వాణి సర్వాణి తే. స్తోతుం త్వాం పరిఫుల్ల నీలనళిన శ్యామాక్షి కామాక్షి మాం. స్తోతుం త్వాం పరిఫుల్ల నీలనళిన శ్యామాక్షి కామాక్షి మాం. వాచాలీకురుతే తథాపి నితరాం त्वत्पादसेवादरः. वाचालीकुरुते तथापि नितरां त्वत्पादसेवादरः. तापिं च स्तबकत्विषे तनुभृतां दारिद्र्यमुद्राद्विषे. तापिं च स्तबकत्विषे तनुभृतां दारिद्र्यमुद्राद्विषे. संसाराख्यतमोमुषे पुररिपोर्वामाङ्कसीमाजुषे. संसाराख्यतमोमुषे पुररिपोर्वामाङ्कसीमाजुषे. कम्पातीरमुपेयुषे कवयतां जिह्वाकुटीं जग्मुषे. कम्पातीरमुपेयुषे कवयतां जिह्वाकुटीं जग्मुषे. विश्वत्राणपुषे नमोऽस्तु सततं तस्मै परं ज्योतिषे. विश्वत्राणपुषे नमोऽस्तु सततं तस्मै परं ज्योतिषे. ये सन्ध्यारुणयन्ति शङ्करजटा कान्तारचन्द्रार्भकम्. ये सन्ध्यारुणयन्ति शङ्करजटा कान्तारचन्द्रार्भकम्. सिन्धूरन्ति च ये पुरन्दरवधू सीमन्तसीमान्तरे. सिन्दूरन्ति च ये पुरन्दरवधू सीमन्तसीमान्तरे. पुण्यं ये परिपक्वयन्ति भजतां काञ्चीपुरे माममी. पुण्यं ये परिपक्वयन्ति भजतां काञ्चीपुरे माममी. पायासुः परमेश्वर प्रणयिनी पादोद्भवाः पांसवः. पायासुः परमेश्वर प्रणयिनी पादोद्भवाः पांसवः. कामाडम्बरपूरया शशिरुचा कम्रस्मितानां त्विषा. कामाडम्बरपूरया शशिरुचा कम्रस्मितानां त्विषा. कामारेरनुरागसिन्धुमधिकं कल्लोलितं तन्वती. कामारेरनुरागसिन्धुमधिकं कल्लोलितं तन्वती. कामाक्षीति समस्तसज्जननुता कल्याणदात्री नृणां. कामाक्षीति समस्तसज्जननुता कल्याणदात्री नृणां. कारुण्याकुलमानसा भगवती कम्पातटे जृम्भते. कारुण्याकुलमानसा भगवती कम्पातटे जृम्भते. कामाक्षीणपराक्रमप्रकटनं सम्भावयन्ती दृशा. कामाक्षीणपराक्रमप्रकटनं सम्भावयन्ती दृशा. श्यामाक्षीरसहोदरस्मितरुचि प्रक्षालिता शान्तरा. श्यामाक्षीरसहोदरस्मितरुचि प्रक्षालिता शान्तरा. वामाक्षी जनमौलिभूषणमणिर्वाचां परा देवता.
वामाक्षी जनमौलिभूषणमणिर्वाचां परा देवता कामाक्षीति विभाति कापि करुणा कम्पातटिन्यास्तटे कामाक्षीति विभाति कापि करुणा कम्पातटिन्यास्तटे श्यामा काचन चन्द्रिका त्रिभुवने पुण्यात्मना मानने श्यामा काचन चन्द्रिका त्रिभुवने पुण्यात्मना मानने सीमा शून्यकवित्ववर्षजननी या कापि कादम्बिनी सीमा शून्यकवित्ववर्षजननी या कापि कादम्बिनी मारारातिमनोविमोहनविधौ काचित्तमः कन्दली मारारातिमनोविमोहनविधौ काचित्तमः कन्दली कामाक्ष्याः करुणाकटाक्षलहरी कामाय मे कल्पताम् कामाक्ष्याः करुणाकटाक्षलहरी कामाय मे कल्पताम् प्रौढध्वान्तकदम्बके कुमुदिनी पुण्याङ्कुरं दर्शयन् प्रौढध्वान्तकदम्बके कुमुदिनी पुण्याङ्कुरं दर्शयन् ज्योत्स्नासङ्गमनेऽपि कोकमिथुनं मिश्रं समुद्भावयन् ज्योत्स्नासङ्गमनेऽपि कोकमिथुनं मिश्रं समुद्भावयन् काळिन्दीलहरीदशां प्रकटयन् कम्रां नभस्यद्भुतां काळिन्दीलहरीदशां प्रकटयन् कम्रां नभस्यद्भुतां कश्चिन्नेत्रमहोत्सवो विजयते काञ्चीपुरे शूलिनः कश्चिन्नेत्रमहोत्सवो विजयते काञ्चीपुरे शूलिनः तन्द्राहीनतमालनीलसुषमै स्थारुण्यलीलागृहैः तन्द्राहीनतमालनीलसुषमैस्तारुण्यलीलागृहैः तारानाथकिशोरलाञ्छित कचैस्ताम्रारविन्देक्षणैः तारानाथकिशोरलाञ्छित कचैस्ताम्रारविन्देक्षणैः मातः सत्क्रियतां मनो मनसिज प्रागल्भ्यनाडिन्धमैः मातः सत्क्रियतां मनो मनसिज प्रागल्भ्यनाडिन्धमैः कम्पातीरचरैर्घनस्तनभरैः पुण्याङ्कुरैः शाङ्करैः कम्पातीरचरैर्घनस्तनभरैः पुण्याङ्कुरैः शाङ्करैः नित्यं निश्चलतामुपेत्य मरुतां रक्षाविधिं पुष्णति नित्यं निश्चलतामुपेत्य मरुतां रक्षाविधिं पुष्णति तेजःसञ्चयपाटवेन किरणामुष्णद्युतेर्मुष्णति तेजःसञ्चयपाटवेन किरणामुष्णद्युतेर्मुष्णति काञ्चीमध्यगता दीप्तिजननी विश्वान्तरे जृम्भते काञ्चीमध्यगता दीप्तिजननी विश्वान्तरे जृम्भते काचिच्चित्रमहो स्मृतापि तमसां निर्वापिका दीपिका काचिच्चित्रमहो स्मृतापि तमसां निर्वापिका दीपिका कान्तैः केसरुचां चयैर्भ्रमरितं मन्दस्मितैः पुष्पितं कान्तैः केसरुचां चयैर्भ्रमरितं मन्दस्मितैः पुष्पितं
कान्त्या पल्लवितं पदाम्बुरुहयोर्नेत्रत्विषापत्रितं कान्त्या पल्लवितं पदाम्बुरुहयोर्नेत्रत्विषापत्रितं कम्पातीरवनान्तरं विदधति कल्याणजन्मस्थली कम्पातीरवनान्तरं विदधति कल्याणजन्मस्थली काञ्ची मध्यमहामणिर्विजयते काचित् कृपाकन्दली काञ्ची मध्यमहामणिर्विजयते काचित् कृपाकन्दली राकाचन्द्रसमानकान्तिवदना नाकाधिराजस्तुता राकाचन्द्रसमानकान्तिवदना नाकाधिराजस्तुता मूकानामपि कुर्वती सुरधुनीनिकासवाग्वैभवम् मूकानामपि कुर्वती सुरधुनीनिकासवाग्वैभवम् श्रीकाञ्चीनगरी विहाररसिका शोकापहन्त्री सताम् श्रीकाञ्चीनगरी विहाररसिका शोकापहन्त्री सताम् एका पुण्यपरम्परा पशुपतेराकारिणी राजते एका पुण्यपरम्परा पशुपतेराकारिणी राजते जाता शीतलशैलतः सुकृतिनां दृश्या परं देहिनां जाता शीतलशैलतः सुकृतिनां दृश्या परं देहिनां लोकानां क्षणमात्र संस्मरणतः सन्तापविच्छेदिनी लोकानां क्षणमात्र संस्मरणतः सन्तापविच्छेदिनी आश्चर्यं बहुखेलनं वितनुते नैश्चल्यमाबिभ्रति आश्चर्यं बहुखेलनं वितनुते नैश्चल्यमाबिभ्रति कम्पायास्तटसीम्नि कापि तटिनी कारुण्यपाथो मयि कम्पायास्तटसीम्नि कापि तटिनी कारुण्यपाथो मयि ऐक्यं येन विरच्यते हरतनौ दम्भावपुंभावके ऐक्यं येन विरच्यते हरतनौ दम्भावपुंभावके रेखायत्कचसीम्नि शेखरदशां नैसाकरी गाहते रेखायत्कचसीम्नि शेखरदशां नैसाकरी गाहते औन्नत्यं मुहुरेति येन समहान्मेनासखः सानुमान् औन्नत्यं मुहुरेति येन समहान्मेनासखः सानुमान् कम्पातीरविहारिणा सशरणास्तेनैव धाम्ना वयं कम्पातीरविहारिणा सशरणास्तेनैव धाम्ना वयम् अक्ष्णोश्च स्तनयोः श्रिया श्रवणयोर्बाह्वोश्च मूलं स्पृशन् अक्ष्णोश्च स्तनयोः श्रिया श्रवणयोर्बाह्वोश्च मूलं स्पृशन् उत्तंसेन मुखेन च प्रतिदिनं द्रुह्यन् पयोजन्मने उत्तंसेन मुखेन च प्रतिदिनं द्रुह्यन् पयोजन्मने माधुर्येण गिरां गतेन मृदुना हंसाङ्गनां ह्रेपयन् माधुर्येण गिरां गतेन मृदुना हंसाङ्गनां ह्रेपयन्
काञ्चीसीम्नि च कास्ति कोऽपि कविता सन्तानबीजाङ्कुरः काञ्चीसीम्नि च कास्ति कोऽपि कविता सन्तानबीजाङ्कुरः खण्डं चान्द्रमसंवतं समनिशं काञ्चीपुरे खेलनं खण्डं चान्द्रमसंवतं समनिशं काञ्चीपुरे खेलनं कालायश्छवितस्करीं तनुरुचिं कर्णे जपे लोचने कालायश्छवितस्करीं तनुरुचिं कर्णे जपे लोचने तारुण्योष्मनखं पचं स्तनभरं जङ्घास्पृशं कुन्तलं तारुण्योष्मनखं पचं स्तनभरं जङ्घास्पृशं कुन्तलं भाग्यं देशिकसञ्चितं मम कदा सम्पादयेदम्बिके भाग्यं देशिकसञ्चितं मम कदा सम्पादयेदम्बिके तन्वानं निजकेलिसौधसरणिं नैसर्गिकीणां गिरां तन्वानं निजकेलिसौधसरणिं नैसर्गिकीणां गिरां केदारं कविमल्लसूक्तिलहरी सस्यश्रियां शाश्वतं केदारं कविमल्लसूक्तिलहरी सस्यश्रियां शाश्वतम् अंहो वञ्चन चुञ्चुकिञ्चन भजे काञ्चीपुरीमण्डनम् अंहो वञ्चन चुञ्चुकिञ्चन भजे काञ्चीपुरीमण्डनं पर्यायच्छ विपाकशासनमणेः पौष्पेशवं पौरुषं पर्यायच्छ विपाकशासनमणेः पौष्पेशवं पौरुषम् आलोके मुखपङ्कजे च दधति सौधाकरीं चातुरीम् आलोके मुखपङ्कजे च दधति सौधाकरीं चातुरीं चूडालं क्रियमाणपङ्कजवनी वैराकरप्रक्रिया चूडालं क्रियमाणपङ्कजवनी वैराकरप्रक्रिया मुग्धस्मेरमुखी घनस्तनतटी मूर्च्छालमध्यां चिता मुग्धस्मेरमुखी घनस्तनतटी मूर्च्छालमध्यां चिता काञ्चीसीमनि कामिनी विजयते काचिज्जगन्मोहिनी काञ्चीसीमनि कामिनी विजयते काचिज्जगन्मोहिनी यस्मिन्नम्बभवत्कटाक्ष रजनीमन्देऽपि मन्दस्मिता यस्मिन्नम्बभवत्कटाक्ष रजनीमन्देऽपि मन्दस्मित ज्योत्स्ना संस्नपिता भवत्यभिमुखी तं प्रत्यहो देहिनं ज्योत्स्ना संस्नपिता भवत्यभिमुखी तं प्रत्यहो देहिनं द्राक्षामाक्षिकमाधुरी मदभरव्रीडाकरी वैखरी द्राक्षामाक्षिकमाधुरी मदभरव्रीडाकरी वैखरी कामाक्षी स्वयमातनोत्यभिश्रुतिं वामे क्षणेव क्षणात् कामाक्षी स्वयमातनोत्यभिश्रुतिं वामे क्षणेव क्षणात् काळिन्दी जलकान्तयस्मितरुचि
स्वर्वाहिनी पाथसि कालिन्दी जलकान्तयस्मितरुचि स्वर्वाहिनी पाथसि प्रौढध्वान्तरुचस्फुटाधर महोलौहित्यसन्ध्योदये प्रौढध्वान्तरुचस्फुटाधर महोलौहित्यसन्ध्योदये माणिक्योपलकुण्डलांशुशिखिनि व्यामिश्रधूमश्रियः माणिक्योपलकुण्डलांशुशिखिनि व्यामिश्रधूमश्रियः कल्याणैकभुवः कटाक्षसुषमाः कामाक्षि राजन्ति ते कल्याणैकभुवः कटाक्षसुषमाः कामाक्षि राजन्ति ते कलकलरणत्काञ्ची काञ्ची विभूषणमालिका कलकलरणत्काञ्ची काञ्ची विभूषणमालिका कचभरलसच्चन्द्रा चन्द्रावतंसधर्मिणी कचभरलसच्चन्द्रा चन्द्रावतंसधर्मिणी कविकुलगिरस्रावं स्रावं मिळत्पुलकाङ्कुरा कविकुलगिरस्रावं स्रावं मिळत्पुलकाङ्कुरा विरचितशिरः कम्पा कम्पातटे परिशोभते विरचितशिरः कम्पा कम्पातटे परिशोभते सरसवचसां वीची वीची भवन्मधुमाधुरी सरसवचसां वीची वीची भवन्मधुमाधुरी भरितभुवना कीर्तिर्मूर्तिर्मनोभवजित्वरी भरितभुवना कीर्तिर्मूर्तिर्मनोभवजित्वरी जननि मनसो योग्यं भोग्यं नृणान्तव जायते जननि मनसो योग्यं भोग्यं नृणान्तव जायते कथमिव विना काञ्चीभूषे कटाक्षतरं गीतं कथमिव विना काञ्चीभूषे कटाक्षतरं गीतं भ्रमरितसरित्कूले नीलोत्पल प्रभयाभया भ्रमरितसरित्कूले नीलोत्पल प्रभयाभया नतजनतमः खण्डी तुण्डीरसीम्नि विजृम्भते नतजनतमः खण्डी तुण्डीरसीम्नि विजृम्भते अचलतपसा मेकः पाकः प्रसूनशरासन अचलतपसा मेकः पाकः प्रसूनशरासन शरासन प्रतिभटमनोहारी नारीकुलैकशिखामणिः प्रतिभटमनोहारी नारीकुलैकशिखामणिः मधुरवचसो मन्दस्मेर मतङ्गजगामिनः मधुरवचसो मन्दस्मेर मतङ्गजगामिनः तरुणिमजुषस्तापिञ्चाभास्तमः परिपन्थिनः तरुणिमजुषस्तापिञ्चाभास्तमः परिपन्थिनः कुचभरनताः कुर्युर्भद्रं कुरङ्गविलोचनाः कुचभरनताः कुर्युर्भद्रं कुरङ्गविलोचनाः कलितकरुणाः काञ्चीभाजः कपालिमहोत्सवाः कलितकरुणाः काञ्चीभाजः कपालिमहोत्सवाः
कमलसुषमा कक्ष्यारोहे विचक्षणवीक्षणाः कमलसुषमा कक्ष्यारोहे विचक्षणवीक्षणाः कुमुदसुकृतक्रीडा चोडालकुन्तलबन्धुराः कुमुदसुकृतक्रीडा चोडालकुन्तलबन्धुराः रुचिररुचिभिस्तापिञ्छश्री प्रपञ्चनचुञ्चवः रुचिभिस्तापिञ्छश्री प्रपञ्चनचुञ्चवः पुरविजयिनः कम्पातीरे स्फुरन्ति मनोरथाः पुरविजयिनः कम्पातीरे स्फुरन्ति मनोरथाः कलितरतयः काञ्चीलीलाविधौ कविमण्डली कलितरतयः काञ्चीलीलाविधौ कविमण्डली वचनलहरी वासन्तीनां वसन्तविभूतयः वचनलहरी वासन्तीनां वसन्तविभूतयः कुशलविधये भूयासुर्मे कुरङ्गविलोचनाः कुशलविधये भूयासुर्मे कुरङ्गविलोचनाः कुसुमविशिखारा ते रक्ष्णां कुतूहलविभ्रमाः